अविचिन्ततत्त्वे गोविन्दमाय पुरुषं तमहं भजामि। एकोऽप्यसौ रचयितुं जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयाय दत्तः। अण्डान्तरस्थपरमाणुचयान्तरस्थं गोविन्दमाय पुरुषं तमहं भजामि। यद्भावभावि तदयो मनुजस्तथैव सम्प्राप्य रूपमहिमासनयानभूषः। सूक्लेवमेव निगमः प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसा प्रतिभाविताभिः ताभिर्ययेव निजरूपतया कलाभिः गोलोक एव निवसत्यखिलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि। प्रेमाजनत्सुरितभक्तिविलोचनेन सन्तः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि। रामादिमूर्तिषु कलानियमेन तिष्ठन् नानावतारमकरोत् भुवनेषु किन्तु कृष्णस्वयं सम्भवत् परमः पुमान्यो गोविन्दमादिपुरुषं तमहं भजामि। यस्य प्रभा प्रभवतो जगदण्डकोटि कोटिष्वशेषमसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि। माया हि यस्य
जगदण्डशतानि सोते त्रैगुण्यतद्विषयभेदवितायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसात्मतया मनस्सु यः प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनां निजधामनिकले च तस्य देवी महेशहरिधाम सुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका चायेव यस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टचेसा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यदा दति विकारविशेषयोगा सञ्जायते न हि ततः पृथगस्ति हेतुः यस्यामृतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं वदामि दीपाचिरेव हृदशान्तरमभ्युपेत्य दीपाय देववृतहेतुसमानधर्मा यस्तागिरेव च विष्णुतया विभक् गोविन्दमादिपुरुषं तमहं वदामि यस्यैकविश्वसितकालमथावलम्ब्य जीवन्विलोमविलजा जगदण्डनाथा विष्णोर्महासहयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वानितां च सकलेषु निजेषु तेजः स्वीयं कियत्प्रकटयच्च विदद्वदत्र ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भा वन्दे प्रणामसमये सकलाभिराजः विघ्नान् विहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मही गगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेषु सवितः सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषु तेजा यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापरिचयस्तुतयस्तपांसि ब्रह्मादिकीचपदगावदयश्च जीवाः यद्धत्तमात्रविभवप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं च भक्तिवाचां गोविन्दमादिपुरुषं तमहं भजामि यन्त्रोदकामसहजप्रणयादिवीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चिन्त्यतस्य सदृशे तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ता परमपुरुषः कल्पतरवो ध्रुवा भूमिश्चिन्तामणि गणमयितोऽयममृतं कथागानं नाट्यं गमनमपि वंशे प्रियसखी चिदानन्दं ज्योतिं परमपि तदास्वादमपि च सयत्र क्षीराब्धि सरति सुरवीरश्च सुमहान् निमेषार्धाब्जो वावलजति न नेत्रापि समयः भजे श्वेतद्वीपं तमः एको लोकमित्यं विदन्तस्ते शब्दक्षितिराचारं कटिकये हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। श्री श्री कृष्ण रुक्मिणी सत्यभामा की कृष्ण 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 हरे हरे राम Krishna
कृष्ण